मध्यप्रदेशस्य निर्वाचने अद्य भाजपादलनेतॄणां महाव्यूहरचना। प्रधानमंत्री मोदी बैतूल, शाजापुर, झाबुआ इत्येतेषु स्थलेषु प्रचारयात्रां कृत्वा इन्दौरनगरे कुर्यात् प्रचारजनसभां। विदिशा जबलपुरयोः अमितशाहः, रतलाम, रायसेन, नरसिंहपुर इत्येतेषु स्थलेषु च जेपी नड्डा कुर्यात् प्रचारयात्राः। कांग्रेस दलेनापि मध्यप्रदेशे सर्वात्मना क्रियते प्रचारः। श्योपुर इत्यत्र मल्लिकार्जुन खड़गेः, विदिशा टीकमगढ़ इत्येतयोः क्षेत्रयोः राहुल गान्धिः, रायपुरे च प्रियंका गान्धी कुर्यात् स्वदलप्रचारम्। तेलंगाना राज्ये केसीआर दलं समेत्य सर्वदलानि सजवं प्रचाराभियाने सन्ति संलग्नानि। राजस्थाने नैर्वाचनिकसङ्गरे अपि भाजपादलीयाः वरिष्ठाः नेतारः तत्रैव कांग्रेस दलं प्रवर्तयेत् गारंटी इति प्रत्याभूति यात्राम्। उत्तरकाश्यां सुरंगवर्तिकार्मिकान् बहिः आनेतुं प्रवर्तन्ते प्रयासाः। मुख्यमंत्री धामी कृतवान् साहाय्योद्धारकार्याणां समीक्षां। दुर्घटनायाः कारणानि ज्ञातुं 6 सदस्यीया समितिः रचिता। लंडन नगरे दीपावली समारोहे विदेशमंत्री डॉक्टर जयशंकरः कृतवान् प्रधानमन्त्रिणः मोदिनः नेतृत्वस्य प्रशंसनम्। तत्र असौ भारतस्य नेतृत्वं, दूरदर्शित्वम् अथ सुशासनम् अतीव महत्वास्पदं विज्ञापितवान्। इस्राएल प्रधानमन्त्रिणा कृतम् उद्घोषणम्। हमास समूहस्य समाप्तिं यावत् भविष्यति युद्धम्। रक्षामन्त्रिणः गैलेंट इत्यस्य कथनं यत् गाजा क्षेत्रे हमास समूहात् अपगतं नियन्त्रणम्। दिल्ल्याम् अद्य प्रभृति अन्ताराष्ट्रियं व्यापारमेलकम्। 13 देशानां प्रदर्शकाः भवेयुः सम्मिलिताः। वसुधैव कुटुम्बकम् इत्यस्ति एषमः मेलकस्य विषयः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। नवंबर मासस्य 17 दिनाङ्के मध्यप्रदेशस्य मतदातारः राज्यस्य राजनैतिकं भाग्यनिर्णयं करिष्यन्ति इति ध्यात्वा तत्र राज्ये भारतीय जनता पार्टी इति दलस्य, कांग्रेस दलस्य च वरिष्ठाः नेतारः निज निज दलयोः समर्थनाय मतदातॄन् आकृष्टुं सजवं प्रचारं समाचरन्ति। मध्यप्रदेशे निर्वाचनमालक्ष्य अद्य प्रधानमंत्री नरेंद्र मोदी बैतूल, शाजापुर, झाबुआ स्थलेषु जनसभाः आयोजयेत्। ततः च असौ इन्दौरनगरे मार्गप्रदर्शनम् अपि करिष्यति। तत्रैव दलस्य वरिष्ठः नेता गृहमन्त्री च अमितशाहः विदिशा जबलपुरयोः जनसभाः सम्बोधयेत्। अत्र क्रमे भाजपादलाध्यक्षः जेपी नड्डा अपि रायसेनस्थले समेत्य नरसिंहपुरे अपि निर्वाचन प्रचारप्रभां जनसभां सम्भालयेत्। एतदतिरिच्य मध्यप्रदेशे निर्वाचनमुद्दिश्य कांग्रेस दलस्य नेतारः अपि सजवं प्रचारं समाचरन्ति। अत्र क्रमे दलस्य अध्यक्षः मल्लिकार्जुन खड़गेः अद्य श्योपुर टीकमगढ़योः राहुल गांधी निर्वाचनजनसभाः आयोजयिष्यतः। तत्रैव प्रियंका गांधी रायपुरे जनप्रचारजनसभां सम्बोधयेत्। तेलंगाना राजस्थानयोः अपि निर्वाचनमुद्दिश्य केसीआर दलं समेत्य सर्वदलानि सजवं प्रचाराभियाने संलग्नानि सन्ति। अत्रान्तरे तेलंगाना राज्ये भाजपादलसत्तारूढ भारत राष्ट्र समिति कांग्रेस दलानां च मध्ये त्रिकोणीयस्पर्धाः अनुमीयमानाः सन्ति। ध्येयं यत् तेलंगानायाः सर्वेषु 19,100 आसनेषु नवंबर मासस्य 30 दिनाङ्के मतदानानि आयोजयिष्यन्ते। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः राजस्थान छत्तीसगढ़ राज्ययोः कांग्रेस प्रशासनमालक्ष्य
भृशम् आलोचनां कृतवान्। हिमाचलप्रदेशस्य हमीरपुरे सः उक्तवान् यत् कांग्रेस् नेतृत्वं तदीयाक्षेपान् उत्तरेत्। अनुराग ठाकुरः तत्र पृष्टवान् राजस्थान छत्तीसगढ़ राज्ययोः कांग्रेस् दलेन विगतेषु निर्वाचनेषु यानि आश्वासनानि कृतानि आसन् तेषां किम् अभवत्। सः एतदपि उक्तवान् यत् भ्रष्टाचारः कांग्रेस् दलस्य चिह्नं संवृत्तम् अस्ति इति। खड़गे जी को जवाब जरूर देना चाहिए। राजस्थान में छत्तीसगढ़ में इनकी सरकारें बनी। राहुल गांधी जी ने 5 साल पहले कहा था बेरोजगारी भत्ता देंगे और 5 लाख नौकरियां देने का वायदा भी किया था। कितने लोगों को नौकरी दे पाए? ना बेरोजगारी भत्ता दिया, ना रोजगार दिया। 19 पेपर लीक स्कैम हुए, 19 पेपर लीक केवल राजस्थान में। छत्तीसगढ़ में तो कोर्ट ने कहा कि कांग्रेस के नेताओं और उनके बच्चों को ही केवल नौकरियां मिली हैं। इसकी दोषी पूरी कांग्रेस पार्टी है। भाई भतीजावाद और भ्रष्टाचार ये कांग्रेस की पहचान बन गई है। जमीन घोटाला, कोयला घोटाला, पेपर लीक से लेकर अब महादेव ऐप घोटाला, हजारों करोड़ रुपए की लूट, ये कांग्रेस का पोल खोलती है कि कांग्रेस कितनी भ्रष्ट है। उत्तराखण्डस्य उत्तरकाशी जनपदे यमुनोत्री राष्ट्रीय राजमार्गे निर्मीयमाणस्य सुरंग इति भूगतमार्गस्य भागः अकस्मात् विच्छिन्नः जातः आसीत्। तत्र अन्तःस्थिताः सर्वेपि 40 जनाः सुरक्षिताः सूच्यन्ते। सर्वानपि बहिरानेतुम् आपत्प्रतीकारबलं सर्वात्मना सन्नद्धम् अस्ति। तत्र निर्माणकार्यरतेभ्यः श्रमिकेभ्यः प्राणवायवादिकं प्राप्यमाणमस्ति। मुख्यमंत्री पुष्कर सिंह धामी घटनास्थलं प्राप्य साहाय्योद्धारकार्याणां समीक्षां कृतवान्। अथ उक्तवान् यत् कर्मिणां बहिरानयनम् अस्माकं प्राथमिकता अस्ति। दुर्घटनायाः कारणानि ज्ञातुं तावत् राज्यप्रशासनेन 6 सदस्यात्मिका अन्वीक्षणसमितिः रचिता, या हि घटनास्थलं निरीक्ष्य दुर्घटनाकारणानि ज्ञापयिष्यति इति। विदेशमंत्री एस जयशंकरः ब्रिटेन यात्रारतः अस्ति। गतदिने विदेशमंत्री ब्रिटेन देशस्य गृहसचिवं जेम्स क्लेवर्ली इत्यमुं मिलितवान्। नेतृद्वयेन भारत ब्रिटेन देशयोः मध्यगतायाः रणनीतिकसहभागितायाः अद्भुतसमर्थनं प्रशंसितम्। अत्रान्तरे उभौ नेतारौ द्विपक्षीयसम्बन्धानाम् इतोपि सुदृढीकरणाय अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चां कृतवन्तौ। विदेशमंत्री एस जयशंकरः एक्स इत्याख्ये सामाजिकसञ्चारपटले उक्तवान् यत् ब्रिटेन गृहसचिवेन समम् अनेकेषु पक्षेषु सविस्तरं चर्चा समाचरिता। अत्रान्तरे उग्रवादार्थिकापराधसुरक्षादिसन्निभेषु अनेकेषु वैश्विकप्रकरणेषु अपि विचारः विहितः। तत्रैव विदेशमंत्री एस जयशंकरः लंदन नगरे आयोजिते दिवाली समारोहे अपि सम्मिलितः अभवत्। अत्रान्तरे सः उक्तवान् यत् गते 1 दशके देशद्वयस्य सम्बन्धाः सुदृढाः सञ्जाताः। अत्रान्तरे सः उक्तवान् यत् गतदशके भारते समागता सामाजिकार्थिकक्रान्तिः प्रधानमन्त्रिणः नरेन्द्रमोदिनः कुशलनेतृत्वस्य एव परिणामत्वेन अस्ति। I began by saying the world has changed, our relationship has changed, UK has changed, India has changed. So you may ask me, what has changed in India? You know the answer. The answer is Modi. Now, I'll give you the long answer. I'll give you the long answer as well. And the long answer actually lies in this range of initiatives that all of you have heard about for the last 10 years. विदेश मंत्री डॉक्टर एस जयशंकरः तत्रैव उक्तवान् यत् एषः न हि केवलं तादृशः देशः अस्ति यो हि समसामयिकसमाह्वानानि प्रत्युत्तरति, प्रत्युत एषः तादृशः अपि देशः अस्ति यः बृहत्तमानि स्वप्नानि पश्यति, बृहत्तमं चिन्तयति, बृहत्तमानि कार्याणि च समाचरति। अत्र चन्द्रयानाभियानम् अद्भुतम् उदाहरणम् अस्ति। It is not just a country which is responding to contemporary challenges. It is also a country which is dreaming big, which is thinking big, which is executing big. And I can't find you a better example of that than the Chandrayaan mission to the moon. I was with the Prime Minister in South Africa when this happened. And we were in the midst of a major international conference.
And, the impact it has made on the thinking of the world, that such a complex mission could be executed in such a competitive manner. I think that the brand enhancement from Chandrayaan is actually phenomenal. दिल्ल्यां वायुगुणवत्तास्तरः पुनरेकवारं निकृष्टश्रेण्याम् अंकितमस्ति। पराली इति सस्यानाम् अवकरज्वालनेन किं च विस्फोटकानां कारणेन प्रदूषणम् अभिवृद्धमस्ति। प्रदूषणमालक्ष्य दिल्ली प्रशासनं हरियाणोत्तरप्रदेशौ आलक्ष्य आक्षेपान् कुर्वदस्ति। तत्रैव एतत्सम्बद्धे एकस्मिन् उपवेशने दिल्ल्याः पर्यावरणमन्त्री गोपालरायः उक्तवान् यत् प्रदूषणनियन्त्रणाय चतुर्थस्तरीयः प्रतिबन्धः प्रवर्तते एव। अगले जो 3-4 दिन का अनुमान है, ये जो एक स्टोरेज की स्थिति बनी है, इसमें अगर और चीजें ऐड होती हैं तो पुनः प्रदूषण का स्तर जो है वो बढ़ने की संभावना देखी जा रही है। इसलिए अभी आज बैठक में निर्णय लिया गया है कि CAQM के अगले आदेश तक ग्रैप 4 के सभी नियम दिल्ली के अंदर लागू रहेंगे, जिसके तहत दिल्ली में BS3 पेट्रोल की गाड़ियां, BS4 डीजल की गाड़ियों पे प्रतिबंध रहेगा संचालन पे। तत्रैव वायुगुणवत्तामालक्ष्य प्रवर्तमानायां राजनीत्यां भाजपादलेन अपि प्रत्युत्तरितं। भाजपादलप्रवक्ता शाहजाद पूनावाला इत्येषः वायुगुणवत्तास्तरमालक्ष्य दिल्ल्याः आम आदमी पार्टी इति दलस्य प्रशासनमेव कारणत्वेन सूचितवान्। तदीयकथनमस्ति यदि उचिते समये राजनीतिं विहाय प्रदूषणनियन्त्रणाय आपदलम् अचिन्तयिष्यत् तर्हि दिल्ल्यां प्रदूषणस्य एषा दुस्स्थितिः न अभविष्यत्। 2018 में कि मुख्य कारण प्रदूषण का पंजाब की पराली है, हमारी सत्ता आएगी 1 साल में समाप्त कर देंगे। भाई सुप्रीम कोर्ट के 2 बार फटकार लगाने के बाद आज भी पराली जल रही है, परंतु फायर क्रैकर्स पर दोष डालना है। मेरा सवाल सिर्फ इतना है कि क्या 9 वर्ष में आप दिल्ली के अंदरूनी कारण जो है प्रदूषण के, डस्ट, उसके लिए कुछ नहीं कर पाए? अद्य प्रभृति अर्थात् नवंबर मासस्य 14 दिनांकतः नवदिल्लीस्थिते प्रगतिमैदानस्थले ऐषमः 42तमं भारतान्ताराष्ट्रियव्यापारमेलकं समारभते। अत्र मेलके आरम्भिकानि 5 दिनानि विशेषतः व्यापारिभ्यः उद्घाटयिष्यन्ते। तावत् सामान्यजनानां प्रवेशः अत्र मेलके 19 दिनांकतः 27 दिनांकं यावत् प्रातः 10 वादनतः सायं 7:30 वादनं यावत् निर्धारितः अस्ति। ध्येयं यत् अत्र मेलके 13 देशानां प्रदर्शकाः सम्मिलिताः भवेयुः। अथ ऐषमः अन्ताराष्ट्रियव्यापारमेलकस्य केन्द्रीयः विषयः वसुधैव कुटुम्बकम् इति अस्ति। 5 दिवसीयस्य दीपोत्सवस्य अन्तर्गतं गोवर्धन पूजा पर्व महत्वभूतं भवति। कार्तिकमासस्य शुक्लपक्षस्य प्रतिपत्तिथौ एतत् पर्व आचर्यते। अन्नकूटनाम्ना अपि एतत् पर्व अभिज्ञायते। मथुरायां तु गतदिने एतत् पर्व आचरितं गतम्। अद्यापि देशस्य विविधेषु भागेषु एतत् पर्व आचरिष्यते। एतस्मिन् पर्वणि गवां गोवर्धनधारिणः श्रीकृष्णस्य च पूजनं भवति। अत्यन्तम् उत्साहेन एतत् पर्व आचर्यते इति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।